विश्वेश्वराय नरकार्णवतारणाय कर्णामृताय शशिशेखरधारणाय धारणाय कर जटाधराय दारिद्र्यदुःखदहनाय नमः शिवाय गौरीप्रियाय रजनीशकलाधराय कालान्तकाय भुजगादिपकङ्कणाय गङ्गाधराय गजराजविमर्दनाय दारिद्र्यदुःखदहनाय नमः शिवाय भक्तप्रियाय भवरोग भयापहाय उग्राय दुःखभवसागरतारणाय ज्योतिर्मयाय गुणनाम सुनृत्यकाय दारिद्र्यदुःखदहनाय नमः शिवाय चर्माम्भराय शवभस्म विलेपनाय फालेक्षणाय मणिकुण्डलमण्डिताय मञ्जीरपादयुगलाय जटाधराय दारिद्र्य दुःख दहनाय नमः शिवाय पञ्चाननाय फलिराज विभूषणाय हेमाङ्कुशाय भुवनत्रय मण्डिताय आनन्दभूमि वरदाय तमोपयाय दारिद्र्यदुःखदहनाय नमः शिवाय भानुप्रियाय भवसागरतारणाय कालान्तकाय कमलासन पूजिताय नेत्रत्रयाय शुभलक्षणलक्षिताय दारिद्र्यदुःखदहनाय दारिद्र्य दहनाय नमः शिवाय रामप्रियाय रघुनाथवरप्रदाय वरप्रदाय नागप्रियाय नरका दारिद्र्य दुःख दहनाय नमः शिवाय मुक्तेश्वराय फलदाय गणेश्वराय गीताप्रियाय वृषभेश्वर वाहनाय माताङ्ग चर्म वसनाय महेश्वराय दारिद्र्यदुःखदहनाय दहनाय नमः शिवाय वसिष्ठेन कृतं स्तोत्रं सर्वरोग निवारणम् शीघ्रं शीघ्रम् पुत्रपौत्रादिवर्धनम् त्रिसन्ध्यम् पटे नित्यं नहि स्वर्गमवाप्नो याति इति स्त्री वसिष्ठ विरचितम् सम्पूर्णम्